इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। बिहार विधानसभायाः निर्वाचनम् अस्मिन् वर्षे द्वयोः चरणयोः क्रमशः नवम्बर मासस्य 6 दिनाङ्के 11 दिनाङ्के च भविष्यति। सहैव मतगणना नवम्बर मासस्य 14 दिनाङ्के भविष्यति। दुर्गापूजायां मूर्ति विसर्जन यात्रावधौ जातानां हिंस्रघटनानाम् अनन्तरम् ओडिशायाः कटकनगरे श्वः प्रातः यावत् निषेधाज्ञा प्रवर्तिता अस्ति। अमेरिकायाः वैज्ञानिको मैरी ई ब्रुनको फ्रेड रामसडेलः च जापानस्य शिमोन साकागुची इत्यनेन सह परधीय प्रतिरक्षा सहिष्णुता इत्यस्मिन् विषये तेषाम् अभूतपूर्व अन्वेषणमधिकृत्य अस्य वर्षस्य फिजियोलॉजी मेडिसिन इत्यस्य विषयस्य नोबेल पुरस्कारं प्राप्तवन्तौ। अपि च भारतेन विश्व पैरा एथलेटिक्स चैम्पियनशिप इत्यस्मिन् क्रीडाद्वन्द्वे 6 स्वर्णपदकान् 9 रजतपदकान् 7 कांस्यपदकान् समेत्य 22 पदकैः सह स्वकीयम् अभियानं सुसम्पन्नम्। अथ वार्ताः विस्तरेण। बिहार विधानसभायाः निर्वाचनम् अस्मिन् वर्षे द्वयोः चरणयोः क्रमशः नवम्बर मासस्य 6 दिनाङ्के 11 दिनाङ्के च भविष्यति। सहैव मतगणना नवम्बर मासस्य 14 दिनाङ्के भविष्यति। निर्वाचनायोगेन अद्य 43 सदस्यभूताय बिहार विधानसभा निर्वाचनाय मतदानकार्यक्रमस्य घोषणा कृता अस्ति। निर्वाचनकार्यक्रमस्य घोषणया सह एव बिहारे आदर्शाचारसंहिता प्रख्यापिता अस्ति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् मुख्य निर्वाचनायुक्तः ज्ञानेश कुमारः अकथयत् यत् राज्ये 43,70,कोटिसंख्याकेभ्यः मतदातृभ्यः 12,790,000 संख्याकानि मतदानकेन्द्राणि निर्मितानि भविष्यन्ति। बिहार के चुनाव 2 फेजेस में होंगे। पहले फेज के डेट गजट नोटिफिकेशन 10 तारीख को आएगा, दूसरे का 13 को। लास्ट डेट ऑफ मेकिंग नॉमिनेशंस पहले फेज की 17 को होगी, दूसरे की 20 को। स्क्रूटनी 18 और 21। विड्रॉल की आखिरी तारीख 20 अक्टूबर और 23 अक्टूबर और डेट ऑफ पोल 6 नवंबर थर्सडे और दूसरा 11 नवंबर ट्यूसडे। काउंटिंग 14 नवंबर को होगी और पूरी चुनावी प्रक्रिया 16 नवंबर तक समाप्त कर ली जाएगी। सः प्रोक्तवान् यत् प्रथमचरणस्य मतदानाय अधिसूचना अस्य मासस्य 10 दिनाङ्के प्रकाशिता भविष्यति। सहैव प्रत्याशिनः 17 दिनाङ्कं यावत् नामाङ्कनं कर्तुं शक्ष्यन्ति। द्वितीयचरणस्य निर्वाचनाय अधिसूचना अस्य मासस्य 13 दिनाङ्के प्रकाशिता भविष्यति। 20 दिनाङ्कं यावत् च प्रत्याशिनः नामाङ्कनं विधातुं शक्नुवन्ति। मुख्य निर्वाचनायुक्तः अकथयत् यत् प्रथमवारं प्रत्येकस्मिन् निर्वाचनक्षेत्रे एकः सामान्य पर्यवेक्षकः प्रयोजयिष्यते, यः आयोगस्य संजयो भूत्वा कार्यं करिष्यति। श्रीकुमारः अकथयत् यत् निर्वाचनप्रक्रियायाः गहननिरीक्षणाय सर्वेषु मतदानकेन्द्रेषु वेबकास्टिंग इति एतत् आयोजयिष्यते। सः पुनः प्रोक्तवान् यत् जनपदाधिकारिणः आरक्ष्याधीक्षकाः च कीदृश्यः अपि हिंसाघटना न सोढुं निर्दिष्टाः सन्ति। सः इदमपि अकथयत् यत् आयोगः राज्ये पर्याप्त केन्द्रीय सशस्त्र आरक्षिबलानां सन्धानं करिष्यति। सहैव मादकपदार्थानाम् अनैतिकधनस्य च व्रजनाव्रजनं प्रति निरीक्षणमपि करिष्यति। दुर्गापूजायां मूर्ति विसर्जन यात्रावधौ जातानां हिंस्रघटनानाम् अनन्तरम् ओडिशायाः कटकनगरे श्वः प्रातः यावत् निषेधाज्ञा प्रवर्तिता अस्ति। विधिव्यवस्थां सुचारुतया समारब्धुम् इंटरनेट इति अन्तर्जालसेवाः अपि कठोर प्रतिबन्धैः सह पिनद्धाः सन्ति। वार्ताहरैः सह वार्तां कुर्वन् अतिरिक्त आरक्षि आयुक्तः नरसिंह भोला इत्यसौ अकथयत् यत् चिकित्सालय आपण ईधनादयः आपातकालीनसेवाः अतिरिच्य निषेधाज्ञायाः अवधौ अन्यानि सर्वाण्यपि व्यावसायिकप्रतिष्ठानानि पिनद्धानि भविष्यन्ति। अवधेयं यत् एषा हिंस्रघटना तदा समारब्धा यदा गत शुक्रवासरस्य रात्रौ केचन स्थानीयजनाः विसर्जनस्य यात्रावधौ उच्चसङ्गीतं विरुध्य आपत्तिं प्रकटितवन्तः। ओडिशायाः मुख्यमन्त्री मोहन चरणमाझी कटकनगरस्य जनान् शान्त्यै सद्भावनायै च सम्प्रार्थितवान्। बिहारस्य मुख्यमन्त्री नीतीश कुमारः अद्य पटना मेट्रो रेल सेवायाः प्रथमचरणस्य उद्घाटनं कृतवान्। 6 वर्षाणां दीर्घतमस्य अवधेः अनन्तरं पटनायां बहुप्रतीक्षिता मेट्रो रेलसेवा अन्ततः सकारात्मकरूपेण समारब्धास्ति।
अवधेयं यत् अस्याः परियोजनायाः निर्माणकार्यं फरवरी मासस्य 19-20सहस्रतमाब्दे प्रधानमन्त्रिणा नरेन्द्रमोदिना समारब्धम्। राज्यस्य प्रथम मेट्रो रेलसेवायाः शुभारम्भेण सह एव पटनावासिनां प्रतीक्षासमयः अवसानम् अगच्छत्। पटना मेट्रो रेलसेवायाः अन्तर्गतम् अद्य अन्तर्राज्यीय बस टर्मिनल भूतनाथ स्टेशन इत्यनयोः मध्ये प्रायोरिटी कॉरिडोर इत्यस्य एलिवेटेड सेक्शन इत्यत्र प्रथमा मेट्रो रेलसेवा समारब्धा अस्ति। अन्येषु रेलस्थानकेषु रेलसेवाः आगामिषु चरणेषु समारप्स्यते। सहैव कार्यं द्रुतगत्या अग्रे वर्धते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अमेरिकायाः वैज्ञानिकौ मैरी ई ब्रुनको, फ्रेड रामसडेलः च जापानस्य शिमोन साकागुची इत्यनेन सह परधीय प्रतिरक्षा सहिष्णुता इत्यस्मिन् विषये तेषाम् अभूतपूर्व अन्वेषणम् अधिकृत्य अस्य वर्षस्य फिजियोलॉजी मेडिसिन इत्यस्य विषयस्य नोबेल पुरस्कारं प्राप्तवन्तौ। प्रतिरक्षा प्रणाली अस्माकं शरीरं विरुध्य आक्रमणं कुर्वद्भ्यः सहस्राधिकेभ्यः सूक्ष्मजीवेभ्यः कथम् अस्मान् रक्षति इति विषयमधिकृत्य वैज्ञानिकेभ्यः एषः पुरस्कारः प्रदत्तः अस्ति। नोबेल समित्या अद्य स्वीडनस्य स्टॉकहोम इत्यत्र एकस्मिन् समारोहे घोषिताः त्रयोऽपि वैज्ञानिकाः नियामक टी कोशिकानाम् अभिज्ञानं कर्तुं सम्मानिताः। अनेन अन्वेषणेन स्वप्रतिरक्षितरोगेषु कर्करोगे अंग प्रत्यारोपणे च नवीनोपचाराणां मार्गं प्रशस्तं कृतमस्ति। 11 मिलियन स्वीडिश क्रोनर मितस्य अयं पुरस्कारः 3 मध्ये समानरूपेण वितरिष्यते। ऋतुविज्ञान विभागेन अद्य जम्मूकश्मीर, उत्तराखण्ड, पञ्जाब, हरियाणा, दिल्ली, NCR चेत्यादीनां क्षेत्राणां कुत्रचित् स्थलेषु भीषणतो अतिभीषणवृष्टेः अनुमानं प्रकटितमस्ति। नवदिल्ल्याः तन्निकटवर्तिषु क्षेत्रेषु च अद्य ओलावृष्टिः इत्यस्यापि सम्भावना अस्ति। आकाशवाण्या सह जाते विशिष्टे संवादे IMD इत्यस्य वरिष्ठः वैज्ञानिकः डॉक्टर R.K. जेनामणि इत्यसौ अकथयत् यत् श्वः आरभ्य राष्ट्रिय राजधानी क्षेत्रे वृष्टेः गतिविधौ न्यूनता भविष्यति। दिल्ली में अभी भी लाइट रेन जारी है, लेकिन आगे रेन का इंटेंसिटी बढ़ेगा और नाइट तक जो है लाइट टू मॉडरेट रेनफॉल होगा। उत्तर भारत का बात करें तो मेनली पश्चिम हिमालय का क्षेत्र में हमारा वार्निंग जो है वेरी हेवी रेन 6 अक्टूबर के लिए है। ऑरेंज कलर का वार्निंग है और हेवी टू वेरी हेवी रेन जम्मू कश्मीर, हिमाचल प्रदेश, उत्तराखंड, पंजाब, हरियाणा के लिए मेनली है। जयपुरस्य सवाई मानसिंह चिकित्सालये अग्निकाण्डस्य घटनायाः अन्वीक्षणाय चिकित्साशिक्षायुक्तस्य अध्यक्षतायां 6 सदस्यानाम् उच्चस्तरीय समितेः ग्रन्थनं कृतमस्ति। ध्यानास्पदं वर्तते यत् अस्यां घटनायां 6 जनानां मृत्युः जाता आसीत्। ह्यः रात्रौ द्वितीये भवनस्थे ट्रामा ICU इत्यत्र अग्निसमुत्थापितः, यत्र 11 रुग्णाः चिकित्सारताः आसन्। ट्रॉमा सेंटर इत्यस्य प्रभारी डॉक्टर अनुराग धाखड़ः अकथयत् यत् शॉर्ट सर्किट इत्यनेन कारणेन अग्निकाण्डम् अभवत्। तीव्रगत्या च अग्निप्रसरणेन विषाक्तवातिः निर्गता, सर्वत्र प्रसरिता च। ट्रॉमा ICU में शॉर्ट सर्किट हुआ और शॉर्ट सर्किट की वजह से एकदम तेजी से आग लगने से वहाँ पर टॉक्सिक गैसेज और वो सब फैलने लगी। तो तुरंत ट्रॉमा सेंटर की टीम है, हमारे जो नर्सिंग ऑफिसर्स हैं, हमारे वार्ड बॉय, हम लोगों ने रेस्क्यू करा उनको और उनको दूसरी जगह पे शिफ्ट किया। 6 तो जो है उनको हम काफी एफर्ट्स के बाद बचा नहीं पाए। उसमें से टोटल 24 तो जो हमने से इवैक्यूएट किए थे, 11 ट्रॉमा ICU और 13 बगल वाले ICU। प्रधानमन्त्रिणा नरेन्द्रमोदिना अस्यां दुर्घटनायां जातेषु मृत्युषु दुःखः प्रकटितः अस्ति। एकस्मिन् सामाजिक सन्देशे श्रीमोदी अकथयत् यत् अनया घटनया तेन अत्यन्तं दुःखम् अनुभूतमस्ति। सहैव मृतकानां परिवारेभ्यः अपि प्रधानमन्त्रिणा स्वकीया संवेदना प्रकटिता अस्ति। राजस्थानस्य मुख्यमन्त्री भजनलाल शर्मा व्रणितेभ्यः उचितं चिकित्सा सौविध्यं प्रदातुम् आश्वासनं प्रायच्छत्। भारतेन नवदिल्ल्याम् आयोजिते विश्व पैरा एथलेटिक्स चैम्पियनशिप इत्यस्मिन् क्रीडाद्वन्द्वे 22 पदकैः सह स्वकीयम् अभियानं सुसम्पन्नम्। येषु 6 स्वर्णपदकानि, 9 रजतपदकानि, 7 कांस्यपदकानि च सम्मिलितानि सन्ति। इति वार्ताः।